स्वाहा स्वाहा पाणमस्तक्य स्वाहा हरिः ओम् अग्ने नमस्ता वरुणप्रोन्नते आदापयज्ञे चन्द्र पृथिव्या शिनो मास मास भजौनाशो यस्मिना प्रणे ओ अमाम्बे अपम्ने अपम्ने ने अपम्ने दाशा अभ्यामहे मित्रा संयोद्रा नमः अभ्यो अशास मित्रा अभ्युमहे नो अपम्महे हरिः ओम शमिधाग्निन्द्र पश्यत घृतैर्वोधायनादेधि आश्वेन हत्याजुहतन सुषमित्थाय शोचिष घृतादेव्रं जोहानन अग्नय जातवेदसे तं समिद्भिरङ्गिरा घृतेन वर्धयामसे बृहच्छाय विष्ठिया उपत्वाग्ने हविष्मतिघृताचीर्यत् हर्यत जुषस्वासमीधो मम भोर्भोवस्मरजारिव भोम्ना भोमिल्वं परिमिरा यशियास्य पृथिवीरमयजने पृष्ठेऽग्निमन्नालामन्नदियायादधे आयमुगो विष्णिरग्रवीर सदनमातरो पुरः पितरो जापयन्तः अन्तस्तारदीरोधनाशिय प्राणादपानवे व्यक्षणवाहि सादिव दिग्गमश्रद्धाम विराजदेव स्वतन्त्राय धीयते प्रतीमस्तो नाहद्योभिः अग्निरजोति चन्द्रवायुपते प्राणापदे वा स्वर्गागस्वर्गाय परधामिवाश्वरे अग्निर्ज्योतिज्योतिरग्ने स्वाहा ओमप्रयन्त अध्वरं मन्त्र भोजे माग्नये आरे अस्मि च शृण्वते अग्निर्मूर्धादिवक्नगत्पति पृथिव्या अय अपाद्गुरेदागुसरिन्नते अग्ने जोहामरवेणो अस्मानये अस्मानवेनोऽग्ने अभ्यामहे प्रणोदग्ने समिधान बृहस्पतिरगः मित्रा वरुण संयोरराट मसेनस्तपदनेन क्लिविषा प्रणो मित्रा अप्सो नसेन नसेन सेग्नेन से हिरण्यवरना हरिणी।